माता पार्वती की जय। আছে মাটিৰ তলত এনেকুৱা হাতটো চলাই কিনে এনেকুৱা হাতটো ঘটি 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 যিখিনিত ৰাখা আছে, মাটিৰ তলতে দিব হাতটো। ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব। চাবলটোত হাত দিব অলপ ঘটেৰ তলত। ॐ देवनाम संवादे मध्यमाने महोदधौर्मन्योऽपीतरा कुम्भाभिधृता कृष्णाशयं सर्वे सर्वदेवतानि देवा सर्वे द्वेष्टिता द्वैतिष्ठन्त भूतानि नमः काम भवत्प्रसादान् पूजा कर्तुं सन्निध्यं कुरमेव देवा प्रसन्नो भव सर्वदा। नमो नमस्ते स्फटिक प्रभाय सुश्वेतहाराय। আজি লক্ষী পূজা আৰু এই লক্ষী মন্দিৰ। नमस्ते ओम गंगे जमुने चैव गोदावरी सरस्वती। আৰু এয়া মা। समर्पयामि। नमः कलशदारुशक्त्यै नमः। वाद्योवाद्यमस्तु। মেলি দিব লাগছে। চাই দিয়ক। Thank you. Welcome, welcome. ধূপ জ্বলাইছি, ধূপ জ্বলাইছি, ধূপ জ্বলাইছি। পিছত।